नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद गणपतिस्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतो गणाध्यक्षो भालचन्द्रो गजाननः द्वादशतानि नामानि यः पठेत् शृणुयादपि। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लां वरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिप्सिद्ध्यार्थसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। ॐ या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमामाद्यां जगद्व्यापणीं शुक्लां ब्रह्मविचारसारपरमामाद्यां जगद्व्यापनीं वीणापुस्तकधारिणीं भयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां च दधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। ॐ या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। आशासुरासि भवदङ्गवल्ली वासेव दासी कृतदुग्धसिन्धुं मन्दस्मितैर्निन्दितशारदेन्दु वन्दे रविन्दासनसुन्दरे त्वाम्। शारदां शारदां भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। सरस्वतीं च तां नौमि वागधिष्ठातृदेवतां देवत्वं प्रतिपद्यन्ते यदनुग्रहतो जनाः। पातु नो निकषग्रावामति हेम्नः सरस्वती अप्राज्ञेतर परिच्छेदं वचसैव करोति सा। शुक्लां ब्रह्मविचारसार परमामाद्यां जगद्व्यापनीं वीणा पुस्तकधारिणीं भयदां जाड्यन्धकारापहाम्। हस्ते स्फाटिकमालिकां च दधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। वीणाधरे विपुलमङ्गलदानशीले भक्तार्तिनाशनि विरिञ्चि हरिसवन्दे कीर्तिप्रदेऽखिलमनोरथदे महार्हे विद्याप्रदायिनी सरस्वती नौमि नित्यम। सभी छात्रों को, विद्यार्थियों को तो यह पाठ अवश्य करना चाहिए। श्वेताब्जपूर्णविमलासन संस्थितेः श्वेताम्बरावृत्तमनोहर मञ्जुगात्रे उद्यन्मनोज्ञसितपङ्कजमञ्जुलास्ये विद्याप्रदायिनी सरस्वती नौमि नित्यम्। मातस्त्वदीयपदपङ्कजभक्तियुक्ता ये त्वां भजन्ति निखिलान् परान् विहाय ते निर्जरत्वमिह यान्ति कलेवरेण भुवः विनिर्मितेन। मोहान्धकारभरिते हृदये मदीये मातः सदैव कुरु वासमुदारभावे स्वीयाखिलावयव निर्मल सुप्रभावे शीघ्रं विनाशय मनोगतमन्धकारम्। शीघ्रं विनाशय मनोगतमन्धकारम्। हे माँ सरस्वती, आप हमारे मन के अंधकार का, हमारे जो मन में जो अंधकार है उसे दूर करके हमें प्रकाशित करो। ब्रह्मा सृजति, ब्रह्मा जगत सृजति पालयतीन्दिरेशः शंभुर्विनाशयति देवी तव प्रभावे न स्यात् कृपा यदि तव प्रकट प्रभावे न स्यो कथंचिदपि चे निज कार्य दक्षा। लक्ष्मीर्मेधाधरा पुष्टिर्गौरी तुष्टिः प्रभा धृतिः एताभिः पाहि तनुभिरिष्टा अभिर्मां सरस्वती। सरस्वत्ये नमो नित्यं, सरस्वत्ये नमो नित्यं, नमो नित्यम। हे सरस्वती, आपको मेरा प्रणाम, प्रतिदिन का प्रणाम हम आपको प्रेषित करते हैं। सरस्वत्ये नमो नित्यं भद्रकाल्ये नमो नमः। हे भद्रकाली, आपको मेरा प्रणाम है। आप कौन हो? वेद वेदांग वेदांग विद्यास्थानेभ्य एव च। वेद वेदांत वेदांग और विद्याओं के जो स्थान हैं उनको मेरा प्रणाम है। सरस्वती महाभागे विद्ये कमललोचने विद्यारूपे विशालाक्षी विद्यां देहि नमोस्तुते। सरस्वती महाभागे विद्ये कमललोचने अविद्यारूपे विशालाक्षी विद्यां देहि नमोस्तुते। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी, प्रसीद परमेश्वरी। परेषां परं पापनाशं परेशं गजेन्द्रस्य कीर्तिं वशानां वरेण्यं जटाजूटमध्ये स्फुरद्गाङ्गवारिं महादेवमेकं स्मरामि स्मरामि। परेषां परं पापनाशं परेशं गजेन्द्रस्य कीर्तिं वशानां वरेण्यं जटाजूटमध्ये स्फुरद्गाङ्गवारिं महादेवमेकं स्मरामि स्मरामि। महादेवमेकं स्मरामि स्मरामि। महादेवमेकं स्मरामि स्मरामि। महेशं सुरेशं सुरारार्तिनाशं विभुं विश्वनाथं विभूत्याङ्गभूषं विरूपाक्षमेन्द्वर्कवहनि त्रिनेत्रं सदानन्दमीडे प्रभो पञ्चवक्त्रम्। गिरीशं गणेशं गले नीलवर्णं गवेन्द्राधिरूढं गणातीतरूपं भवं भास्वरं भस्मनाभूषिताङ्गं भवानी कलत्रं भजे पञ्चवक्त्रम्। शिवाकान्त शम्भो शशाङ्कार्धमौले महेशान शूलिन् जटाजूटधारिन् त्वमेको जगत व्यापको विश्वरूपा प्रसीद प्रसीद प्रभो पूर्णरूपा। परात्मानमेकं जगद्बीजमाद्यं निरीहं निराकार मोंकार वेद्यं यतो जायते पाल्यते येन विश्वं तमीशं भजे लीयते यत्र विश्वं। महादेवमेकं स्मरामि स्मरामि। महादेवमेकं स्मरामि स्मरामि। परेषां परं पापनाशं परेशं गजेन्द्रस्य कीर्तिं वशानां वरेण्यं जटाजूटमध्ये स्फुरद्गाङ्गवारिं महादेवमेकं। त्र्यम्बकं स्मरामि स्मरामि। न भूमिर्न चापो न वह्निर्न वायोर्न चाकाशमास्ते न तन्द्रा न निन्द्रा न ग्रीष्मो न शीतं न देशो न वेशो न यस्यास्ति मूर्ते त्रिमूर्ति तमीडे। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां तुरीयं तमः पारमाद्यान्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। नमस्ते नमस्ते। हे प्रभु विश्वमूर्ते विश्वनाथ महादेव, नमस्ते नमस्ते विभो विश्वमूर्ते। नमस्ते नमस्ते चिदानन्दमूर्ते। नमस्ते नमस्ते तपोयोगगम्य। नमस्ते नमस्ते श्रुतिज्ञानगम्य। प्रभो शूलपाणे विभो विश्वनाथ महादेव शंभो महेश त्रिनेत्रा। शिव शांता स्मरारे पुरारे त्वदन्यो वरेण्यो न मान्यो न गण्यः। शंभो महेश करुणामय शूलपाणे गौरीपते पशुपते पशुपापनाशिन्। काशीपते करुणया जगदेतदेकः त्वं हंसि पासि विदधासि महेश्वरोऽसि। त्वत्तो जगत् भवति देव भव स्मरारे त्वय्येव तिष्ठति जगन्मृड विश्वनाथ। त्वय्येव गच्छति लयं जगदेतदिशा लिंगात्मकं हर चराचर विश्वरूपिन्। शिवोऽहं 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 शिवोऽहं। ॐ या कुन्दे तुषारहार धवला या शुभ्रवस्त्रावृता या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। ॐ।